ॐ श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। देवान् इंद्रादीन् भावयत वर्धयत अनेन यज्ञेन ते देवाः भावयन्तु आप्याययन्तु वृष्ट्यादिना वह युष्मान् एवं परस्परम् अन्योन्यं भावयन्तः श्रेयः परं मोक्षलक्षणं ज्ञानप्राप्तिक्रमेण अवाप्स्यथ स्वर्गं वा परं श्रेयः अवाप्स्यथ। किंच इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्तेस्तेन एव सः। इष्टान् अभिप्रेतान् भोगान् हि वह युष्मभ्यं देवाः दास्यन्ते वितरिष्यन्ति स्त्रीपशुपुत्रादीन् यज्ञभाविताः यज्ञैः वर्धिताः तोषिताः इत्यर्थः। तैः देवैः दत्तान् भोगान् अप्रदाय अदत्त्वा आण्डुण्यम् अकृत्वा इत्यर्थः। एभ्यः देवेभ्यः यः भुङ्क्ते स्वदेहेन्द्रियाणि एव तर्पयन्ति स्तेनः एव तस्करः एव सः देवादि स्वापहारी। ये पुनः यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पापाः ये पचन्त्यात्मकारणात्। देव यज्ञादीन् निवर्त्य तच्छिष्टम् अशनम् अमृताख्यम् अशितुं शीलम् येषां ते यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः सर्वपापैः चुल्यादि पंचसूनाकृतैः प्रमादकृतहिंसादिजनितैः च अन्यैः। ये तु आत्मंभरयः भुञ्जते ते तु अघं पापं स्वयम् अपि पापाः ये पचन्ति पाकं निवर्तयन्ति आत्मकारणात् आत्महेतोः। इतश्च अधिकृतेन कर्म कर्तव्यम् जगच्चक्र प्रवृत्ति हेतुः हि कर्म कथम् इति उच्यते। अन्नाद् भवन्ति भूतानि पर्जन्यादन्न संभवः यज्ञाद् भवति पर्जन्यः यज्ञः कर्म समुद्भवः। अन्नात् भुक्तात् लोहितरेतः परिणतात् प्रत्यक्षं भवन्ति जायन्ते भूतानि पर्जन्यात् वृष्टेः अन्नस्य संभवः अन्नसंभवः। यज्ञात् भवति पर्जन्यः अग्नौ प्रास्ताहुतिः सम्यक् आदित्यम् उपतिष्ठते आदित्यात् जायते वृष्टिः वृष्टेः अन्नं ततः प्रजा इति स्मृतेः। यज्ञः अपूर्वम् सः च यज्ञः कर्म समुद्भवः
ऋत्विक् यजमानयोः च व्यापारः कर्म तत्समुद्भवः यस्य यज्ञस्य अपूर्वस्य सह यज्ञः कर्म समुद्भवः तच्च एवं विधं कर्म कुतः जातम् इति आह कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं यज्ञम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् कर्म ब्रह्मोद्भवं ब्रह्म वेदः सः उद्भवः कारणं प्रकाशः यस्य तत् कर्म ब्रह्मोद्भवं विद्धि विजानीहि ब्रह्म पुनः वेदाख्यम् समुद्भवम् अक्षरं ब्रह्म परमात्मा समुद्भवः यस्य तत् अक्षरसमुद्भवम् ब्रह्म वेदः इत्यर्थः यस्मात् साक्षात् परमात्माख्यात् अक्षरात् पुरुषनिश्वासवत् समुद्भूतं ब्रह्म तस्मात् सर्वार्थप्रकाशकत्वात् सर्वगतं सर्वगतम् अपि सत्यं नित्यं सदा यज्ञविधिप्रधानत्वात् यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः अघायुरिन्द्रियारामः मोघं पार्थ स जीवति एवम् इत्थम् ईश्वरेण वेदयज्ञपूर्वकं जगच्चक्रं प्रवर्तितं न अनवर्तयति इह लोके यः कर्मणि अधिकृतः सन् अघायुः अघं पापम् आयुः जीवनं यस्य सः अघायुः पापजीवनः इति यावत् इन्द्रियारामः इन्द्रियैः आरामः आरमणम् आक्रीडा विषयेषु यस्य सः इन्द्रियारामः मोघं वृथा हे पार्थ सः जीवति तस्मात् अज्ञेन अधिकृतेन कर्तव्यम् एव कर्म इति प्रकरणार्थः प्राक् आत्मज्ञाननिष्ठा योग्यता प्राप्तेः तादर्थ्येन कर्मयोगानुष्ठानम् अधिकृतेन अनात्म अनात्मज्ञेन कर्तव्यम् एव इति एतत् न कर्मणामणारम्भात् इत्यतः आरभ्य शरीरयात्रापि च ते न प्रसिद्धेद कर्मणः इति एवम् अन्तेन प्रतिपाद्य यज्ञार्थात् कर्मणोऽन्यत्र इत्यादिना मोघं पार्थ स जीवति इति एवम् अन्तेन अपि ग्रन्थेन प्रासङ्गिकम् अधिकृतस्य अनात्मविदः कर्मानुष्ठाने बहु कारणम् उक्तम् तद् अकरणे च दोषसङ्कीर्तनं कृतम् एवं स्थिते किम् एवं प्रवर्तितं चक्रं सर्वेण अनुवर्तनीयम् आहोस्वित् पूर्वोक्तकर्मयोगानुष्ठानोपायप्राप्याम् अनात्मविदः ज्ञानयोगेन एव निष्ठाम् आत्मवद्भिः साङ्ख्यैः अनुष्ठेयाम् अप्राप्तेन एव इति एवम् अर्थम् अर्जुनस्य प्रश्नम् आशङ्क्य स्वयमेव वा शास्त्रार्थस्य विवेकप्रतिपत्त्यर्थम् एतं वै तम् आत्मानं विदित्वा निवृत्तमिथ्याज्ञानाः
सन्तः ब्राह्मणाः मिथ्याज्ञानवद्भिः अवश्यं कर्तव्येभ्यः पुत्रैषणादिभ्यः व्युत्थायाथ भिक्षाचर्यं शरीरस्थितिमात्रप्रयुक्तं चरन्ति न तेषाम् व्यतिरेकेण अन्यत् कार्यम् अस्ति इति एवं श्रुत्यर्थम् इह गीताशास्त्रे प्रतिपिपादयिषितम् आविष्कुर्वन् आह भगवान् यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते यः तु सांख्यः आत्मज्ञाननिष्ठः आत्मरतिः आत्मनि एव रतिः न विषयेषु यस्य सः आत्मरतिः एव स्यात् भवेत् आत्मतृप्तश्च आत्मना एव तृप्तः न अन्नरसादिना सह मानवः मनुष्यः सन्न्यासी आत्मनि एव च सन्तुष्टः सन्तोषः हि बाह्यार्थलाभे सर्वस्य भवति तम् अनपेक्ष आत्मनि एव च सन्तुष्टः सर्वतः व विततृष्णः इति एतत् यः ईदृशः आत्मवित् तस्य कार्यं करणीयं न विद्यते न अस्ति इत्यर्थः किञ्च नैव तस्य कृतेनार्थः नाकृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः नैव तस्य कृतेनार्थः नाकृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः नैव तस्य परमात्मरतेः कृतेन कर्मणा अर्थः प्रयोजनम् अस्ति अस्तु तर्हि अकृतेन अकरणेन प्रत्यवायाख्यः अनर्थः न अकृतेन इह लोके कश्चिदपि प्रत्यवायप्राप्तिरूपः आत्महानिलक्षणः वा नैव अस्ति न च अस्य सर्वभूतेषु ब्रह्मादिस्थावरान्तेषु भूतेषु कश्चित् अर्थव्यपाश्रयः प्रयोजननिमित्तक्रियासाध्यः व्यपाश्रयः व्यपाश्रयणम् आलम्बनं किञ्चित् कञ्चित् भूतविशेषम् आश्रित्य न साध्यः कश्चिद् अर्थः अस्ति येन तदर्था क्रिया अनुष्ठेया स्यात् न त्वम् एतस्मिन् सर्वतः सम्प्लुतोदकस्थानीये सम्यग् दर्शने वर्तसे यतः एव तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः तस्मात् असक्तः संगवर्जितः सततं सर्वदा कार्यं कर्तव्यं नित्यं कर्म समाचर निवर्तय असक्तो हि यस्मात् समाचरन् ईश्वरार्थं कर्म कुर्वन् परं मोक्षम् आपनोति पुरुषः सत्त्वशुद्धिद्वारेण इत्यर्थः यस्माच्च कर्मणैव हि संसिद्धिः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि कर्मेण एव हि यस्मात् पूर्वे क्षत्रियाः
विद्वांसः संसिद्धिं मोक्षं गन्तुम् आस्थिताः प्रवृत्ताः के जनकादयः जनकाश्वपतिप्रभृतयः यदि ते प्राप्तसम्यग्दर्शनाः ततः लोकसंग्रहार्थं प्रारब्धकर्मत्वात् कर्मणा सह एव असन्न्यस्य एव कर्म संसिद्धिम् आस्थिताः इत्यर्थः। अथ अप्राप्त सम्यक् दर्शनाः जनकादयः तदा कर्मणा सत्त्वशुद्धिसाधनभूतेन क्रमेण संसिद्धिम् आस्थिताः इति व्याख्येयः श्लोकः। अथ मन्यसे पूर्वैः अपि जनकादिभिः अजानद्भिः एव कर्तव्यं कर्म कृतम् तावता न अवश्यम् अन्येन कर्तव्यं सम्यक् दर्शनवता कृतार्थेन इति। तथापि प्रारब्धकर्मायत्तः त्वं लोकसंग्रहम् एव अपि लोकस्य उन्मार्गप्रवृत्तिनिवारणं लोकसंग्रहः तम् एव अपि प्रयोजनं सम्पश्यन् कर्तुम् अर्हसि। लोकसंग्रहः किमर्थं कर्तव्यः इति उच्यते। यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। यत् यत् कर्म आचरति करोति श्रेष्ठः प्रधानः तत्तदेव कर्म आचरति इतरः अन्यः जनः तद् अनुगतः। किंच सः श्रेष्ठः यत् प्रमाणं कुरुते लौकिकं वैदिकं वा लोकः तत् अनुवर्तते तद् एव प्रमाणीकरोति इत्यर्थः। यदि अत्र ते लोकसंग्रहकर्तव्यतायां विप्रतिपत्तिः तर्हि मां किं न पश्यसि। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किंचन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि। न मे मम पार्थ न अस्ति न विद्यते कर्तव्यं त्रिषु अपि लोकेषु किंचन किंचिदपि। कस्मात् न अनवाप्तम् अप्राप्तम् अवाप्तव्यं प्रापणीयं तथापि वर्ते एव च कर्मणि अहम्। यदि ह्यहं न वर्तेय जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। यदि हि पुनः अहं न वर्तेय जातु कदाचित् कर्मणि अतन्द्रितः अनलसः सन् मम श्रेष्ठस्य सतः वर्त्म मार्गम् अनुवर्तन्ते मनुष्याः हे पार्थ सर्वशः सर्वप्रकारैः। उत्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं संकरस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः। उत्सीदेयुः विनश्येयुः इमे सर्वे लोकाः लोकस्थितिनिमित्तस्य कर्मणः अभावात् न कुर्यां कर्म चेत् अहम् किंच संकरस्य च कर्ता स्याम् तेन कारणेन उपहन्याम् इमाः प्रजाः। प्रजानाम् अनुग्रहाय प्रवृत्तः उपहरतीम् उपहतीम् उपहननं कुर्यात् इत्यर्थः। मम ईश्वरस्य अनुनुरूपम् आपद्येत
यदि पुनः अहम् इव त्वं कृतार्थबुद्धिः आत्मवित् अन्यः वा तस्य अपि आत्मनः कर्तव्य अभावे अपि परानुग्रहः एव कर्तव्यः इति आह। सक्ताः कर्मण्यविद्वांसः यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहम्। सक्ताः कर्मणि अस्य कर्मणः फलं मम भविष्यति इति केचित् अविद्वांसः यथा कुर्वन्ति भारत कुर्याद् विद्वान् आत्मवित् तथा असक्तः सन् तद्वत् किमर्थं करोति तच्छृणु। चिकीर्षुः कर्तुम् इच्छुः लोकसङ्ग्रहम् एवं लोकसङ्ग्रहं चिकीर्षः न मम आत्मविदः। कर्तव्यम् अस्ति अन्यस्य वा लोकसङ्ग्रहं मुक्त्वा ततः तस्य आत्मविदः इदम् उपदिश्यते। न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन्। बुद्धेः भेदः बुद्धिभेदः मया इदं कर्तव्यं भोक्तव्यं च अस्य कर्मणः फलम् इति निश्चयरूपायाः निश्चयरूपायाः बुद्धेः भेदनं चालनं बुद्धिभेदः तं न जनयेत् न उत्पादयेत् अज्ञानाम् अविवेकिनां कर्मसङ्गीनां कर्मणि आसक्तानाम् आसङ्गवतां किं नु कुर्यात् जोषयेत् कारयेत् सर्वकर्माणि विद्वान् स्वयं तदेव अविदुषां कर्म युक्तः अभियुक्तः समाचरन्। अविद्वानज्ञः कथं कर्मसु सज्जते इति आह। प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते। प्रकृतेः प्रकृतिः प्रधानं सत्वरजस्तमसां गुणानां साम्यावस्था तस्याः प्रकृतेः गुणैः विकारैः कार्यकरणरूपैः क्रियमाणानि कर्माणि लौकिकानि शास्त्रीयाणि च सर्वशः सर्वप्रकारैः अहङ्कारविमूढात्मा कार्यकरणसङ्घातात्मप्रत्ययः अहङ्कारः तेन विविधं नानाविधं मूढः आत्मा अन्तःकरणं यस्य सः अयं कार्यकरणधर्मा कार्यकरणाभिमानी अविद्यया कर्माणि आत्मनि मन्यमानः तत्तत्कर्मणाम् अहं कर्ता इति मन्यते। यः पुनः विद्वान् तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते। तत्त्ववित् तु महाबाहो कस्य तत्त्ववित् गुणकर्मविभागयोः गुणविभाग गुणविभागस्य कर्मविभागस्य च तत्त्ववित् इत्यर्थः। गुणाः करणात्मकाः गुणेषु विषयात्मकेषु वर्तन्ते न आत्मा इति मत्वा न सज्जते सक्तिं न करोति। ये पुनः प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान्
कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् प्रकृतेः गुणैः सम्यक् मूढाः सम्मोहिताः सन्तः सज्जन्ते गुणानां कर्मसु गुणकर्मसु वयं कर्म कुर्मः फलाय इति तान् कर्मसङ्गिनः अकृत्स्नविदः कर्मफलमात्रदर्शिनः मन्दान् मन्दप्रज्ञान् कृत्स्नवित् आत्मवित् स्वयं न विचालयेत् बुद्धिभेदकरणम् एव चालनं तत् न कुर्यात् इत्यर्थः कथं पुनः कर्मण्यधिकृतेन अज्ञेन मुमुक्षुणा कर्म कर्तव्यम् इति उच्यते मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः मयि वासुदेवे परमेश्वरे सर्वज्ञे सर्वात्मनि सर्वाणि कर्माणि सन्न्यस्य निक्षिप्य अध्यात्मचेतसा विवेकबुद्ध्या अहं कर्ता ईश्वराय भृत्यवत् करोमि इति अनया बुद्ध्या किंच निराशीः त्यक्ताशीः निर्ममः मम भावश्च निर्गतः यस्य तव सः त्वं निर्ममः भूत्वा युध्यस्व विगतज्वरः विगतसन्तापः विगतशोकः सन् इत्यर्थः यत् एतत् मम मतं कर्म कर्तव्यम् इति सप्रमाणम् उक्तं तत्तथा ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः ये मे मदीयम् इदं मतं नित्यम् अनुतिष्ठन्ति अनुवर्तन्ते मानवाः मनुष्याः श्रद्धावन्तः श्रद्धधानाः अनुसूयन्तः असूयां च मयि परमगुरौ वासुदेवे अकुर्वन्तः मुच्यन्ते ते अपि एवं भूताः कर्मभिः धर्माधर्माख्यैः ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः ये तु तद्विपरीताः एतत् मम मतम् अभ्यसूयन्तः निन्दन्तः न अनुतिष्ठन्ति न अनुवर्तन्ते मे मतम् सर्वेषु ज्ञानेषु विविधं मूढाः ते सर्वज्ञानविमूढान् तान् विद्धि जानीहि नष्टान् नाशं गतान् अचेतसः अविवेकिनः कस्मात् पुनः कारणात् त्वदीयं मतं न अनुतिष्ठन्ति परधर्मान् अनुतिष्ठन्ति स्वधर्मं च न अनुवर्तन्ते त्वत्प्रतिकूलाः कथं न बिभ्यति त्वच्छासनातिक्रमदोषात् तत्र आह सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति सदृशम् अनुरूपं चेष्टते चेष्टां करोति कस्य स्वस्याः स्वकीयायाः प्रकृतेः प्रकृतिर्नाम
पूर्वकृतधर्मधर्मादिसंस्कारः वर्तमानजन्मादौ अभिव्यक्तः सा प्रकृतिः तस्याः सदृशम् एव सर्वे सर्वे जन्तुः ज्ञानवान् सर्वः जन्तुः ज्ञानवान् अपि चेष्टते किं पुनः मूर्खः तस्मात् प्रकृतिं यान्ति अनुगच्छन्ति भूतानि प्राणिनः निग्रहः निषेधरूपः किं करिष्यति मम वा अन्यस्य वा यदि सर्वः जन्तुः आत्मनः प्रकृतिसदृशम् एव चेष्टते न च प्रकृतिशून्यः कश्चित् अस्ति ततः पुरुषकारस्य विषयानुपपत्तेः शास्त्रानर्थशक्यप्राप्तौ इदम् उच्यते इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ इन्द्रियस्येन्द्रियस् इन्द्रियस्य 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 अर्थे सर्वेन्द्रियाणाम् अर्थे शब्दादिविषये इष्टे रागः अनिष्टे द्वेषः इत्येवं प्रतीन्द्रियार्थं रागद्वेषौ अवश्यं भाविनौ तत्र अयं पुरुषकारस्य शास्त्रार्थस्य च विषयः उच्यते शास्त्रार्थे प्रवृत्तः पूर्वम् एव रागद्वेषयोः वशं न आगच्छेत् या हि पुरुषस्य प्रकृतिः सा रागद्वेषपुरः पुरस्सरैव स्वकार्ये पुरुषं प्रवर्तयति तदा स्वधर्मपरित्यागः परधर्मानुष्ठानं च भवति यदा पुनः रागद्वेषौ तत्प्रति प्रतिपक्षेण नियमयति तदा शास्त्रदृष्टिः एव पुरुषः भवति न प्रकृतिवशः तस्मात् तयोः रागद्वेषयोः वशं न आगच्छेत् यतः तौ हि अस्य पुरुषस्य परिपन्थिनौ श्रेयो मार्गस्य विघ्नकर्तारौ तस्करौ इव पथीत्यर्थः तत्र रागद्वेषप्रयुक्तः मन्यते शास्त्रार्थम् अपि अन्यथा परधर्मोऽपि धर्मत्वात् अनुष्ठेयः एव इति तत् असत् श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः श्रेयान् प्रशस्यतरः स्वो धर्मः स्वधर्मः विगुणः अपि विगतगुणो गुणः अपि अनुष्ठीयमानः परधर्मात् स्वनुष्ठितात् साद्गुण्येन सम्पादिताद् अपि स्वधर्मे स्थितस्य निधनं मरणम् अपि श्रेयः परधर्मे स्थितस्य जीवितात् कस्मात् परधर्मः भयावहः नरकादिलक्षणं भयम् आवहति यतः यद्यपि अनर्थमूलं ध्यायतो विषयान् पुंसः इति रागद्वेषौ ह्यस्य परिपन्थिनौ इति च उक्तम् विक्षिप्तम् अनवधारितं च तद् उक्तम् तत् संक्षिप्तं निश्चितं च इदम् एव इति ज्ञातुम् इच्छन् अर्जुनः उवाच ज्ञाते हि तस्मिन् तद् उच्छेदाय यत्नं कुर्याम् इति अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः अथ केन हेतुभूतेन प्रयुक्तः सन् राज्ञेव भृत्यः अयं पापं कर्म चरति आचरति
पुरुषः पुरुषः स्वयं अनिच्छन् अपि हे वार्ष्णेय वृष्णिकुलप्रसूत बलात् इव नियोजितः राज्ञेव इति उक्तः दृष्टान्तः शृणुत्वं तं वैरिणं सर्वानर्थकरं यं त्वं पृच्छसि इति भगवान् उवाच। श्रीभगवानुवाच काम एष क्रोध एषः रजोगुणसमुद्भवः महाशनो महापाप्मा विद्धेनमिह वैरिणम् ऐश्वर्यस्य समग्रस्य धर्मस्य यशसः श्रियः वैराग्यस्याथ मोक्षस्य षण्णाम्भग इतीङ्गणा ऐश्वर्यादिषट्कं यस्मिन् वासुदेवे नित्यम् अप्रतिबद्धत्वेन सामस्त्येन च वर्तते उत्पत्तिं प्रलयं च एव भूतानाम् आगतिं गतिं वेत्ति विद्याम् अविद्यां च स वाच्यः भगवान् इति उत्पत्त्यादिविषयं च विज्ञानं यस्य सः वासुदेवः वाच्यः भगवान् इति कामः एषः सर्वलोकशत्रुः यत् निमित्ता सर्वानर्थप्राप्तिः प्राणिनां सः एषः कामः प्रतिहतः केनचित् क्रोधत्वेन परिणमते अतः क्रोधः अपि एषः एव रजोगुणसमुद्भवः रजश्च तत् गुणश्च रजोगुणः सः सः समुद्भवः यस्य सः कामः रजोगुणसमुद्भवः रजोगुणस्य वा समुद्भवः कामः हि उद्भूतः रजः प्रवर्तयन् पुरुषं प्रवर्तयति तृष्णया हि अहं कारितः इति दुःखिनां रजः कार्ये सेवादौ प्रवृत्तानां प्रलापः श्रूयते महाशनः महत् अशनम् अस्य इति महाशनः अतः एव परमात्मा महापाप्मा क्षम्यताम् महापाप्मा कामेन हि प्रेरितः जन्तुः पापं करोति अतः विद्धिम् एनं कामम् इह संसारे वैरिणम् कथं वैरी इति दृष्टान्तैः प्रत्याययति धूमेना धूमेनाव्रियते वह्निः यथादर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् धूमेन सहजेन आव्रियते वह्निः प्रकाशात्मकः अप्रकाशात्मकेन यथा वा आदर्शः मलेन च यथा उल्बेन च जरायुना गर्भवेष्टनेन आवृतः आच्छादितः गर्भः तथा तेन इदम् आवृतम् किं पुनः तत् इदं शब्दवाच्यं यत् कामेन आवृतम् इति उच्यते आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च आवृत्तम् एतेन ज्ञानं ज्ञानिनः नित्यवैरिणा ज्ञानी हि जानाति अनेन अहम् अनर्थे प्रयुक्तः इति पूर्वमेव दुःखी च भवति नित्यम् एव अतः असौ ज्ञानिनः नित्यवैरि न तु मूर्खस्य स हि कामं तृष्णाकाले मित्रम् इव पश्यन् तत्कार्ये दुःखे प्राप्ते जानाति तृष्णया अहं दुःखित्वम् आपादितः इति न पूर्वमेव अतः ज्ञानिनः एव नित्यवैरी किं रूपेण कामरूपेण कामः इच्छा एव रूपम् अस्य इति कामरूपः तेन दुष्पुरेण दुःखेन पूरणम् अस्य इति दुष्पूरः तेन अनलेन न अस्य अलम् पर्याप्तिः विद्यते इत्यनलः तेन च
किम अधिष्ठानः पुनः कामः ज्ञानस्य आवरणत्वेन वैरी सर्वस्य लोकस्य इति अपेक्षायाम् आह। ज्ञाते हि शत्रोः अधिष्ठाने सुखेन निबर्हणं कर्तुं शक्यते इति। इन्द्रियाणि मनो बुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येषः ज्ञानमावृत्य देहिनम्। इन्द्रियाणि मनो मनः बुद्धि हि च अस्य कामस्य अधिष्ठानम् आश्रयः उच्यते। एतैः इन्द्रियादिभिः आश्रयैः विमोहयति विविधं मोहयति एषः कामः ज्ञानम् आवृत्य आच्छाद्य देहिनं शरीरिणम्। यतः एवं तस्मात् त्वम् इन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजह्येनं ज्ञानविज्ञाननाशनम्। तस्मात् त्वम् इन्द्रियाणि आदौ पूर्वमेव नियम्य वशीकृत्य भरतर्षभ पाप्मानं पापाचरं कामं प्रजहीहि परित्यज्य एव प्रकृतं वैरिणं ज्ञानविज्ञाननाशनं ज्ञानं शास्त्रतः आचार्यतः च आत्मादीनाम् अवबोधः विज्ञानं विशेषतः तद् अनुभवः तयोः ज्ञानविज्ञानयोः श्रेयः प्राप्तिहेत्वोः नाशनं नाशकरं प्रजहिहि आत्मनः परित्यज्य इत्यर्थः। इन्द्रियाण्यादौ नियम्य कामं शत्रुं जहिहि इति उक्तम्। तत्र किमाश्रयः कामं जह्यात् इति उच्यते। इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः। इन्द्रियाणि श्रोत्रादीनि पञ्चदेहस्थूलं बाह्यं परिच्छिन्नं च अपेक्ष्य सौक्ष्म्यान्तरत्व व्यापित्वाद्यपेक्षया पराणि प्रकृष्टानि आहुः पंडिताः। तथा इन्द्रियेभ्यः परं मनः संकल्पविकल्पात्मकम् तथा मनसः तु परा बुद्धिः निश्चयात्मिका। तथा यः सर्वदृश्येभ्यः बुध्यन्तेभ्यः आभ्यन्तरः यं देहिनम् इन्द्रियादिभिः आश्रयैः युक्तः कामः ज्ञानावरणद्वारेण मोहयति इति उक्तम्। बुद्धेः परतस्तु सः सः बुद्धेः द्रष्टा पर आत्मा ततः किम् एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम्। एवं बुद्धेः परम् आत्मानं बुद्ध्वा बुद्ध्वा नहीं, बुद्ध एवं बुद्धेः परं बुद्धा आत्मानं बुद्धा ज्ञात्वा संस्तभ्य सम्यक् स्तम्भनं कृत्वा आत्मानं स्वेन एव आत्मना संस्कृतेन मनसा सम्यक् समाधाय इत्यर्थः। जहि एनं शत्रुं हे महाबाहु कामरूपं दुरासदं दुःखेन आसदः आसदनं प्राप्तिः यस्य तं दुरासदं दुर्विज्ञेय अनेक विशेषम इति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः इति।
श्रीमत्परमहंस परिव्राजक आचार्य पूज्यपाद श्री शंकर भगवता कृतौ श्रीमद्भगवद्गीता भाष्ये कर्म प्रशंसा योगः नाम तृतीयः अध्यायः। ओम शांति शांति शांति।